ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते। ॐ गौर्यै नमः। ॐ गणेशजनन्यै नमः। ॐ गुहाम्बिकायै नमः। ॐ जगन्मात्रे नमः। ॐ गिरितनूभवायै नमः। ॐ वीरभद्रप्रसवे नमः। ॐ विश्वव्यापिन्यै नमः। ॐ विश्वरूपिण्यै नमः। ॐ अष्टमूर्त्यात्मिकायै नमः। ॐ अष्टदारिद्र्यशमन्यै नमः। ॐ शिवायै नमः। ॐ शाम्भव्यै नमः। ॐ शाङ्कर्यै नमः। ॐ बालायै नमः। ॐ भवान्यै नमः। ॐ हैमवत्यै नमः। ॐ पार्वत्यै नमः। ॐ पापनाशिन्यै नमः। ॐ नारायणांशजायै नमः। ॐ नित्यायै नमः। ॐ निर्मलायै नमः। ॐ अम्बिकायै नमः। ॐ हिमाद्रिजायै नमः। ॐ वेदान्तलक्षणायै नमः। ॐ कर्मब्रह्मामय्यै नमः। ॐ गङ्गाधरकुटुम्बिन्यै नमः। ॐ मृडान्यै नमः। ॐ मुनिसंसेव्यायै नमः। ॐ मालिन्यै नमः। ॐ मेनकात्मजायै नमः। ॐ कुमार्यै नमः। ॐ कन्यकायै नमः। ॐ दुर्गायै नमः। ॐ कलिदोषविघातिन्यै नमः। ॐ कात्यायन्यै नमः। ॐ भद्रदायिन्यै नमः। ॐ माङ्गल्यदायिन्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ मञ्जुभाषिन्यै नमः। ॐ महेश्वर्यै नमः। ॐ महामायायै नमः। ॐ मन्त्राराज्यायै नमः। ॐ महाबलायै नमः। ॐ सत्यै नमः। ॐ सर्वमय्यै नमः। ॐ सौभाग्यदायै नमः। ॐ कामकलनायै नमः। ॐ काङ्क्षितार्थप्रदायै नमः। ॐ चन्द्रार्कायुत नमः। ॐ ताटङ्कायै नमः। ॐ चिदम्बरशरीरिण्यै नमः। ॐ श्रीचक्रवासिन्यै नमः। ॐ देव्यै नमः। ॐ कामेश्वरपत्न्यै नमः। ॐ कमलायै नमः। ॐ मारारातिप्रियार्धाङ्गिन्यै नमः। ॐ पुत्रपौत्रवरप्रदायै नमः। ॐ पुण्यायै नमः। ॐ कृपापूर्णायै नमः। ॐ कल्याण्यै नमः। ॐ कमलायै नमः। ॐ अचिन्त्यायै नमः। ॐ त्रिपुरायै नमः। ॐ त्रिगुणाम्बिकायै नमः। ॐ पुरुषार्थप्रदायै नमः। ॐ सत्यधर्मरतायै नमः। ॐ सर्वरक्षिण्यै नमः। ॐ शशाङ्करूपिण्यै नमः। ॐ सरस्वत्यै नमः। ॐ विरजायै नमः। ॐ स्वाहायै नमः। ॐ स्वदायै नमः। ॐ प्रत्यङ्गिराम्बिकायै नमः। ॐ आर्यायै नमः। ॐ दाक्षायिण्यै नमः। ॐ दीक्षायै नमः। ॐ सर्ववस्तूत्तमोत्तमायै नमः। ॐ शिवाभिनामधेयायै नमः। ॐ श्रीविद्यायै नमः। ॐ प्रणवार्धस्वरूपिण्यै नमः। ॐ ह्रीङ्कार्यै नमः। ॐ नादरूपायै नमः। ॐ सुन्दर्यै नमः। ॐ षोडशाक्षरदेवतायै नमः। ॐ महागौर्यै नमः। ॐ श्यामलायै नमः। ॐ चण्ड्यै नमः। ॐ भगमालिन्यै नमः। ॐ बगलायै नमः। ॐ मातृकायै नमः। ॐ शूलिन्यै नमः। ॐ अमलायै नमः। ॐ अन्नपूर्णायै नमः। ॐ अखिलागमसंस्तुतायै नमः। ॐ अम्बायै नमः। ॐ भानुकोटिसमुज्झतायै नमः। ॐ परायै नमः। ॐ सीतांशुकृतशेखरायै नमः। ॐ सर्वकालसुमङ्गल्यै नमः। ॐ सोमशेखर्यै नमः। ॐ अमरसंसेव्यायै नमः। ॐ अमृतेश्वर्यै नमः। ॐ बाल्याराधितभूतदायै नमः। ॐ हिरण्यायै नमः। ॐ सूक्ष्मायै नमः। ॐ हरिद्राकुङ्कुमाराज्यायै नमः। ॐ सर्वभोगप्रदायै नमः। ॐ मार्कण्डेयवरप्रदायै नमः। ॐ सुखसच्चित्सुधारसायै नमः।